यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षत्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन्यत दाता पुरस्ताद्यमुपाजहार चक्रप्रविद्वान् प्रतितस्रतस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते येन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमसन् देहनाकं महिमानस्य सन्दे पूर्वे साध्याः सन्दिदे अद्यः सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विततद्रूपमेति तत्पुरुषस्य विश्वमगमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पास्तां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्म्यगे चं ब्राह्म्यं जनयन्तः देव सहस्रशीर्षं देवं विश्वशम्भुवं नारायणं देवमक्षरं परमं पदं विश्वतः परमं नित्यं